ॐ श्रौत्रार्हन्ति चणैर्गुणैर्महर्षिभिरहर्तिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र लकारार्थप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र षष्ठः पाठः गतपाठः प्रवृत्तः। अस्मिन् षष्ठे पाठे तत्र सर्वादौ अस्माभिः अनवक्लृप्त्यमर्षयोरकिंवृत्तेऽपि इति विगतपाठे आरब्धस्य सूत्रस्य अर्थः दृष्टः। तत्र आदौ तावत् अनवक्लृप्तिः नाम असम्भावना इति पठितम्। अमर्षः नाम अक्षमा इति च पठितम्। ततः तत्र अनवक्लृप्त्यर्थे अमर्षे च अर्थे गम्यमाने अकिंवृत्ते अपि लिङ्लृटौ स्तः इति सूत्रस्य अस्य अर्थः दृष्टः। उदाहरणं दृष्टं। न सम्भावयामि न मर्षये वा भवान् हरिं निन्देत् निन्दिष्यति वा इति। ततः किंवृत्ते अपि उदाहरणं दृष्टं। कः कतरः कतमः वा हरिं निन्देत् निन्दिष्यति वा। लृङ् पूर्वदेव नाम ओताप्योः इत्यादिकं तत्र लिङ्निमित्ते लृङ् इति अपि च भूते इत्यादयः विषयाः पूर्वदेव अत्रापि सम्बध्यन्ते इत्युक्तं। ततः किङ्किलास्थ्यर्थेषु लृट् इति सूत्रं पठितं। तत्र किङ्किल इति शब्दप्रयोगे अस्त्यर्थानां च प्रयोगे सति तत्र धातोः लृट् इति प्रत्ययः भवति इति सूत्रस्य अर्थः दृष्टः। तत्रोक्तम् अनवक्लृप्त्यमर्षयोः इत्येतत् ग्रहायाञ्च इति यावदनुवर्तते। ग्रहायाञ्च इति सूत्रं यावत् अनुवर्तते इति। अतः क्लृप्तयोः अनवक्लृप्त्यमर्षयोः इति विषयः अत्रापि सम्बध्यते इति। तत्र उदाहरणं किङ्किलेति समुदायः क्रोधद्योतकः। नैव उदाहरणं तु तत्र अग्रे, परन्तु पूर्वं तत्र उक्तं किङ्किल इति समुदायः क्रोधद्योतकः भवति, उपपदत्वेन प्रयुज्यते। अस्त्यर्थाः अस्ति भवति विद्यतयः, लिङः अयम् अपवादः भवति इत्यपि उक्तं। ततः न शद्दधे न मर्षये वा किङ्किलतं शूद्रान्नं भोक्ष्यसे। अस्ति भवति विद्यते वा शूद्रिं गमिष्यसि इति पठितम्। अत्र लृङ् न भवति, नाम लिङ्निमित्तत्वं नास्ति, अतः लृङः अपि अत्र विषयः, लृङ् अत्र न भवति इति उक्तं। तदनन्तरम् अग्रे जातु यदोर्लिङ् इति सूत्रम् अस्माभिः पठितं। जातु अपि च यद् इत्यनयोः प्रयोगे सति लिङ् इति भवति। लृटः एषः अपवादः इत्युक्तम्। तत्र वार्तिकं पठितं। यदा यद्योरुपसङ्ख्यानं नाम सूत्रे यदा अपि च यदि इत्यनयोः द्वयोः अपि अस्मिन् लिङः विधाने उपसङ्ख्यानं कर्तव्यम् इति। जातु यद्यदा यदि वा त्वादृशो हरिं निन्देन् नावकल्पयामि न मर्षयामि इति उदाहरणानि तत्र दृष्टानि। ततः अग्रे तत्र उक्तं लृङ् अत्र प्राग्वदेव भवति, अतः लिङ्निमित्तत्वम् अत्र भवति। अतः
तदनन्तरं तत्र सूत्रं पठितं यच्च यत्रयोः इति। यच्च यत्र वा त्वमेवं कुर्याः न शब्दधे न मर्शयामि। अत्रापि यच्च यत्रयोः प्रयोगे सत्यपि तत्र लिङ् इति लकारः भवति उक्ते अर्थे। यच्चेति समुदाये यत्र शब्दे च प्रयुज्यमाने अनवक्लृप्तमर्षयोर्लिङ् स्यात् इति तस्य अर्थः व्याख्यायां दृष्टः। लिङ्निमित्तत्वात् पक्षे लृङ् इति तु भवत्येव, नाम भविष्यति लिङ् लृङ्, भूते च विकल्पेन लृङ् इति भवत्येव। ततः गर्हायाञ्च इति सूत्रं पठितम्। अत्र अनवक्लृप्तमर्षयोः इति निवृत्तं भवति इत्युक्तं सूत्रस्य अर्थः दृष्टः। यच्च यत्रयोः योगे गर्हायान् लिङेव स्यात्। सूत्रस्य उदाहरणानि दृष्टानि, नाम एकेन एव वाक्येन सर्वाणि उदाहरणानि उक्तानि। यच्च यत्र वा त्वं शूद्रं याजयेः अन्याय्यं तत् इति। तदनन्तरं चित्रीकरणे च इति सूत्रं पठितं। यच्च यत्र वा त्वं शूद्रं याजयेः आश्चर्यमेतत्, नाम आश्चर्ये गम्यमाने। अत्र लिङ्लकारः भवति इति अर्थः। याजयेः इति लिङ् दृष्टः। तदनन्तरं शेषे लृडयदौ इति सूत्रं पठितं। तस्य अर्थः दृष्टः। यच्च यत्राभ्याम् अन्यस्मिन् उपपदे चित्रीकरणे गम्ये धातोर्लृट् स्यात् इति। आश्चर्यम् अन्धः नाम कृष्णं द्रक्ष्यति इति उदाहरणं तत्र दृष्टम्। अयदौ यदि नोच्येत तर्हि आश्चर्यं यदि मूकोऽधीत इत्यत्रापि तत्र लृट् स्यात्। परन्तु यदि इति प्रयोगः अस्ति, अतः लृट् अत्र शेषे लृडयदौ इत्यनेन न जातः। अयदौ इति दलनिवेशकारणात्। तदनन्तरम् उदाप्योः समर्थयोर्लिङ् इति सूत्रं पठितं। तत्र उत अपि अनयोः समानार्थकयोः प्रयोगे सत्यपि लिङ् भवति इति। तत्र बाढम् इत्यर्थे अनयोः तुल्यार्थता भवति इत्युक्तम्। समर्थयोः इत्यत्र च शकन्दुहादित्वात् पररूपमपि अस्माभिः विचारितम्। ततः उदाहरणं दृष्टम्। उत अपि वा हन्यादगंहरिः। ततः प्रत्युदाहरणं दृष्टं समर्थयोः। किम् उत दण्डः पतिष्यति अभिधास्यद्वारम् इति द्वयं प्रत्युदाहरणं दृष्टं। तत् प्रश्नः प्रच्छादनं च गम्यते इत्युक्तम्। ततः इतः प्रभृति लिङ्निमित्ते क्रियादिपत्तौ भूते अपि नित्यो लृङ् इत्युक्तम्। तदनन्तरं कामप्रवेदने कच्चिदिति सूत्रम् अस्माभिः पठितं। तस्य अर्थः दृष्टः। स्वाभिप्रायाविष्करणे गम्यमाने लिङ् स्यात् न तु कच्चिति। कामो मे भुञ्जीत भवान् इति उदाहरणं दृष्टम्। अकच्चिदिति किं? कच्चिज्जीवति। कच्चिदित्येतस्य प्रयोगे सति तत्र लिङ् न भवति, लडेव भवति। कच्चिज्जीवति यतः सूत्रे अकच्चिति इत्युक्तम् अतः इति। एतावान् विशेषः अस्माभिः गते पाठे पठितः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। कामप्रवेदने कच्चिति अकच्चितीति चेदः तदाह न तु कच्चितीति सर्वलकारापवादः। अभिप्रायः इच्छा काम इति। भवान् भुञ्जीतेति कामः इच्छेत्यर्थः। अत्र लिङ् निमित्तस्य सत्त्वात् क्रियादिपत्तौ भूतेऽपि नित्यं लिङ्। प्रश्ने एव अयं कामप्रवेदनद्योतकी प्राप्तिः। अत्र कच्चित् शब्दस्य इच्छार्थकत्वाभावाद् इच्छार्थेष्विति पक्षमाणं नात्र प्रवर्तते।
इति एतावत्पर्यन्तः च व्याख्यातः भागः अस्माभिः गते पाठे पठितः। अयम् अस्माकं क्रमे तत्र षष्ठः पाठः अस्य लकारार्थप्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् अस्माकं क्रमे लकारार्थप्रकरणस्य अस्य सप्तमः पाठः आरब्धो भवति। तत्र अस्य सप्तमस्य पाठस्य आरम्भः अस्माभिः अग्रिमसूत्रद्वारा क्रियते। अग्रिमं सूत्रं भवति व्याख्याता इङ्गितं करोति सम्भावने। मूले पश्यामश्चेत् सम्भावने लमिति चेत् सिद्धाप्रयोगे इत्यस्ति। अत्र सूत्रे सम्भावने इति सप्तम्यन्तं भवति पदम्। अलम् इति अव्ययं भवति। इति इत्यपि अव्ययं भवति। तृतीयं पदम् इति अस्ति खलु, तदपि अव्ययं भवति। चेत् इत्यपि अव्ययं भवति। त्रीणि अव्ययानि युगपत्सूत्रे वर्तन्ते। अलम् इति चेत् सिद्धाप्रयोगे इति सप्तमी विभक्तेः एकवचनान्तं भवति पदम्। न प्रयोगः अप्रयोगः नैतत्पुरुषः भवति। सिद्धः अप्रयोगः यस्य सः सिद्धाप्रयोगः। तस्मिन् सिद्धाप्रयोगे बहुव्रीहिः भवति। उताप्योः समर्थयोर्लिङ् लिङ् धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र सम्बध्यन्ते। अग्रे उच्यते, नाम सूत्रार्थः अस्माभिः द्रष्टव्यः वर्तते। तदर्थं केचन विशेषाः अत्र वर्तन्ते। ते विशेषाः अवलोकनीयाः अस्माभिः वर्तन्ते। तत्र उच्यते अलमर्थोऽत्र प्रौढिः इति। मूले उक्तमस्ति खलु, अलम् इत्येतस्य कः अर्थः ग्राह्यः इति चेत् प्रौढिः इति अर्थः अत्र अलम् इत्येतस्य ग्राह्यः। तर्हि प्रौढिः नाम का? तत्र व्याख्याता सरलीकृत्य वदति प्राप्तिः इत्यर्थः, पर्याप्तिः इत्यर्थः। दैत्येभ्यः हरिरलं प्रभुः इति पूर्वम् अस्माभिः उदाहरणं दृष्टं खलु, वा न वा? तद्वदेव इदमपि। नाम पर्याप्तिः इति अर्थः वर्तते। यथा तत्र दैत्येभ्यः हरिः पर्याप्तः इति अलम् इत्यनेन ज्ञायते। तद्वत् प्रकृतेपि पर्याप्तिः इत्येतस्मिन् अर्थे अलम् इति अस्ति इति बुद्धौ स्थापयामः। अलमर्थोत्तर प्रौढिः इत्येतस्य अयमभिप्रायः भवति, नाम पर्याप्तिः। उदाहरणे इतोपि स्पष्टता भविष्यति अलमर्थस्य। व्याख्याता अग्रे कथयति विपरिणम्यते इति मूले उक्तं खलु। सम्भावनम् इति अलम् इति च प्रथमया सप्तम्या च विपरिणम्यते, एवं खलु। सामान्यतया पङ्क्तेः अर्थं पश्यामः। सूत्रसम्भावने इति सप्तम्यन्तं दृश्यते खलु, सप्तमी विभक्तेः एकवचनान्ततया यद् दृश्यते खलु, अलम् इति च अव्ययम् अस्ति, एवं खलु। तर्हि तत्र सम्भावनम् अलम् इति च प्रथमया सप्तम्या च, नाम तत्र अलम् इति वस्तुतः सामान्यतया प्रथमान्तं वर्तते। अव्ययेषु अपि विभक्तिकल्पना भवति खलु, रूपभेदः न स्यात्।
अथवा अलमित्येतस्य प्रकृतेः अनुकरणं क्रियते चेत् सूत्रार्थपूर्तिदृष्ट्या अत्र नाम विभक्तिविपरिणामः द्रष्टव्यः। तर्हि क्षन्तव्यः। सम्भावनम् इति अलम् इति च प्रथमया सप्तम्या च विवृण्वते। नाम को अर्थः? नाम सम्भावना इति सप्तम्यन्तं वर्तते, तस्य सम्भावनम् एवं प्रथमान्ततया विपरिणामः द्रष्टव्यः। अलम् इति तत्र प्रथमान्तं चेत् तस्य सप्तम्यन्ततया विपरिणामः द्रष्टव्यः। सूत्रे वस्तुतः विपरीतमस्ति। सूत्रे सप्तम्यन्तं सम्भावना इति अस्ति, अलम् इति प्रथमान्तम् इति सद्यः स्वीकुर्मः। तत्र सम्भावना इति सप्तम्यन्तं प्रथमान्ततया, अलम् इति च सप्तम्यन्ततया विपरिणम्यते। तर्हि सम्भावनम् अलमि इति विभक्तिविपरिणामद्वारा भवेत्। अस्य विभक्तिविपरिणामस्य प्रयोजनमस्ति, तद् वक्ष्यते, अचिरेण अग्रे स्पष्टीभविष्यति। सद्यः एवं विभक्तिविपरिणामद्वारा एवमेव अत्र रूपाणि लभ्यन्ते। सम्भावने इति सप्तम्यन्तं चेत् सम्भावनम् इति प्रथमान्तं लभ्यते, अलम् इति प्रथमान्तं चेत् अलमि इति। अलम् इति प्रकृतेः अनुकरणमपि कुर्मः यदि, तर्हि सप्तमीविभक्तेः एकवचने अलमि इति लभ्यते। सम्यक्। व्याख्याता अधुना किं कथयति पश्यामः। सम्भावने इति यत् सप्तम्यन्तं तद् आवर्त्य प्रथमया सम्भावनमिति च विपरिणम्यते। तस्य आवर्तनं क्रियते। आवर्तनं नाम पुनः एकवारं तस्य अत्र पाठः कल्पनीयः। यथा अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इत्यत्र प्रत्यय इति आवर्तते, अतः प्रत्ययान्तं च वर्जयित्वा इति अर्थः तत्र आवर्तनेन क्रियते खलु। तद्वत् प्रकृतेपि सम्भावनम् इति आवर्तनीयम् इति भावः। यस्य नाम आवृत्या द्वितीयः यः लब्धः, एवं खलु, तत्र प्रथमा कर्तव्या इति भावः। समीचीनम्। अग्रे कथयति। यत्तु अलम् इति प्रथमान्तं, सत्यं तत् प्रथमान्तमेव अस्ति सूत्रे वस्तुतः, तद् आवर्त्य सप्तम्या अलमी इति च विपरिणम्यते इत्यर्थः। एवं खलु। अग्रे कथयति। छान्दसं विभक्तिव्यत्ययम् आश्रित्य इति शेषः। व्यत्ययविषये वयमग्रे पठिष्यामः। प्रकृते योऽयं व्यत्ययः कर्तव्यः, नाम एवं विभक्तिविपरिणामः यः अत्र चिन्तनीयः, सः छान्दसं व्यत्ययं पुरस्कृत्य कर्तव्यः इति भावः। एवं खलु। ततः अग्रे कथयति। तथा च सम्भावने इति सप्तम्यन्तं सम्भावनं प्रथमान्तं च लभ्यते। तथा अलमिति प्रथमान्तम् अलमि इति सप्तम्यन्तं च लभ्यते। एवं खलु। मया मध्ये किमपि काचित् पङ्क्तिः न त्यक्ता खलु। अस्तु, न त्यक्तं किमपि। अस्तु, अग्रे कथयति। तत्र सम्भावने इति सप्तम्यन्तम् अर्थनिर्देशपरम्। एवं खलु। विपरिणामः कृतः, तर्हि सूत्रसम्भावने नाम किमर्थमयं विभक्ति आवर्तनं कृत्वा विभक्तिविपरिणामः अयं कुतः? तत्र मन्दं मन्दं सः विषयः स्फुटः भविष्यति, परन्तु आदौ अस्तु। इदानीं स्वाभावेन सप्तम्यन्तं यद् दृश्यमानमेव अस्ति सूत्रे, स्वाभावेन पठितमेव अस्ति यत् साक्षात्, तत् अर्थनिर्देशपरं, नाम सम्भावनार्थे गम्यमाने इति अर्थः एकः लभ्यते। तदाह सम्भावने अर्थे लिङ् स्यात्। मूले पश्यन्तु। सम्भावने अर्थे लिङ् स्यात्।
अग्रे गच्छति। उत्कट अन्यतरकोटिकं ज्ञानं सम्भावनमित्युच्यते। सम्भावनं नाम किम्? अत्र सम्भावनस्य अर्थः व्याख्यात्रा उच्यमानः वर्तते। उत्कटम् अन्यतरकोटिकं ज्ञानं यद् भवति नाम विशिष्टं ज्ञानं तत् सम्भावनम् इत्युच्यते। उदाहरणे इतोपि स्फुटता भविष्यति। अग्रे गच्छति। इदानीं सप्तम्यन्तं सम्भावना इति किमर्थं नाम अर्थनिर्देशपरमस्ति। सम्भावने अर्थे गम्यमाने इत्येतदर्थं सप्तम्यन्तम्। इदानीं विभक्तिविपरिणामद्वारा तस्य प्रथमान्तता अपि कल्पिता अस्ति खलु व्यत्ययद्वारा। चेत् तत्र उच्यते सम्भावनमिति प्रथमान्तं तु अलमिति प्रथमान्तेन विशेष्यते। समीचीनं। सूत्रे अलम् इति अस्ति एव यत् तद् अलम् इत्यनेन विशेष्यते। सम्भावनम् अलम्। कथयति इति हि हेतौ नाम सूत्रे इति यत् अव्ययं पठितं वर्तते तद् हेत्वर्थे वर्तते, कारणार्थे वर्तते। तदाह तच्चेदिति पश्यन्तु। तच्चेत् सम्भावनम् अलम्। सम्भावने अर्थे लिङ् स्यात् इति सप्तम्यन्तस्य अर्थः आयातः प्रथमान्ततया विवृणामः यः कृतः तस्य अलम् इत्यनेन विशेष्यविशेषणभावः भवति। अतः तच्चेत् सम्भावनम् अलम् इति सम्यक् व्याख्यायते। तत्सम्भावनम् अलं पर्याप्तिहेतुकं चेत् इत्यन्वयः। एतावता एतावान् अर्थः अस्माभिः सूत्रस्य ज्ञातः वर्तते। तत्सम्भावनं पुनः पश्यन्तु। तत्सम्भावनम् अलं पर्याप्तिहेतुकं चेत् अलम् इत्यस्य अर्थः कः? पर्याप्तिहेतुः। यतः इति हेत्वर्थे प्रयुक्तं खलु अलमिति इत्यत्र। अतः तत्सम्भावनम् अलं पर्याप्तिहेतुकं। सम्भावनं च नाम तदुक्तमेव विशिष्टज्ञानं। उत्कट अन्यत्र कोटिकज्ञानं सम्भावनम् इति उक्तम्। अतः सम्भावनं तत्सम्भावनम् अलं पर्याप्तिहेतुकं चेत् इत्यन्वयः। इदानीं मूले सूत्रे सिद्धः प्रयोगे इत्यपि अस्ति खलु तद्विषये कथयति। अपि च अलम् इति सप्तम्यन्ततया अपि विवृणामः कृतः अस्ति। तस्य क्व विनियोगः भविष्यति तदपि अचिरेण वक्ष्यते। अस्तु आदौ सिद्धः प्रयोगे इत्येतस्मिन् विषये उच्यमानं वर्तते। अत्र समासः अस्माभिः यद्यपि पूर्वमुक्तः तथापि विशेषः कश्चन उच्यमानः अस्ति। पश्यन्तु। षिधधातोः ज्ञानार्थकात् मतिबुद्धि इति वर्तमाने कर्मणि क्ते सिद्धशब्दः। सिद्धशब्दस्य सिद्धिः अत्र उच्यमानः वर्तते। षिधधातोः धात्वादेशः सः इति भवति। क्तप्रत्यये सति वर्तमाने क्तप्रत्यये सति सिद्धशब्दः सिद्ध्यति। कथयति सिद्धे गम्यमाने अलमर्थे। सिद्धे अर्थात् गम्यमाने तस्य अलमर्थः कः? पर्याप्त्यर्थः। नाम पर्याप्त्यर्थे गम्यमाने अप्रयोगः यस्य सः सिद्धः प्रयोगः। यस्य प्रयोगः न क्रियते सः सिद्धः प्रयोगः। सः सिद्धः प्रयोगः कः? अलम् इत्येव। अलम् इत्येतस्य विशेषणम् इदं सिद्धः प्रयोगे इति कथयति। तस्मिन् इति विग्रहः। अलमीति सप्तम्यन्तम् अत्र विशेष्यसमर्पकं सम्बध्यते। नाम सिद्धः प्रयोगे कस्मिन्? सिद्धः प्रयोगे अलमि। सिद्धस्य अप्रयोगे एवं खलु। सिद्धः अप्रयोगः यस्य, सिद्धे गम्यमाने अपि अर्थे अप्रयोगः यस्य सः सिद्धः प्रयोगः।
तच्च अलमेव। सिद्धाप्रयोगे अलमि अस्तु। अलमः विशेषणत्वेन स्वीकृतं चेत् सिद्धाप्रयोगम् इति वक्तव्यम्। यतः अलम् इति अव्ययभूतं नपुंसकं खलु। स्पष्टतार्थं सिद्धाप्रयोगः इति उक्तं स्यात् पुंसि इति चिन्तयामि। वस्तुतः नपुंसकलिङ्गे वक्तव्यं विग्रहवेलायां यदुच्यमानम् अस्ति। सरलतया इतोपि कथयति अग्रे अलं शब्दप्रयोगं विनापि तदर्थे गम्यमाने इति यावत्। अलम् इत्येतस्य शब्दस्य प्रयोगः न क्रियते चेदपि तस्य अर्थे गम्यमाने तत्र संभावने अर्थे लिङ् भवति इति भावः। तच्चेत् संभावनम् अलम् इत्यपि अवगन्तव्यं। तत्संभावनं पर्याप्तिहेतुकम् अलं हेतुकम् अर्थात् पर्याप्तिहेतुकं स्यात् इति भावः। तदाह सिद्धाप्रयोगे सतीति इति मूले उक्तमेव। अलमिति शेषः सिद्धाप्रयोगे सति यदि तत् अलं तत्र न प्रयुक्तं भवति, नाम तस्य अर्थः गम्यमानः भवति परन्तु तस्य प्रयोगः न भवति, तदा संभावने लिङ् भवति इति एतावत्पर्यन्तम् अस्माभिः विशिष्टः अत्र सूत्रार्थः दृष्टः। तत्र विभक्तिविपरिणामस्यापि कथम् अन्वयः सूत्रार्थस्य अवान्तरवाक्येषु स्थितः वर्तते अथवा अन्वयः सम्भवति सिद्ध्यति इति अयं विषयः अस्माभिः अत्र सम्यक्तया दृष्टः। एवं किल। उदाहरणम् अधुना पश्यामः। कथयति अपि गिरिमिति मूले पश्यन्तु। अपि गिरिं शिरसा भिन्द्यात्। पश्यन्तु अत्र अलमः प्रयोगः नास्ति परन्तु अलमर्थः अस्ति। पर्याप्तिहेतुकं संभावनम् अत्र वर्तते। तद् व्याख्याता बोधयन् अस्ति अग्रे। बलवन्तं पुरुषम् अधिकृत्य अत्युक्तिरियम्। अतिशयोक्तिः अस्ति परन्तु बलवन्तं पुरुषम् उद्दिश्य एव इदम् उच्यमानं वर्तते। कथयति प्रायेण शिरसा गिरिं भेत्तुम् अयं समर्थः इत्यर्थः। शिरसा गिरिं भेत्तुम् अयं समर्थः नाम पर्याप्तः, नाम अयं पर्याप्तः वर्तते, तावान् बलवान् एषः वर्तते। कथयति गिरिभेदसम्भावनस्य सामर्थ्यहेतुकत्वद्योतकः अपि शब्दः अत्र भवति। अपि गिरिं शिरसा भिन्द्यात्। कथयति अत्र लिङ् निमित्तसत्वात् क्रियातिपत्तौ भूते लृङ्। लिङ् निमित्तसत्त्वं प्रकृते वर्तते, अतः क्रियातिपत्तौ तु भूते लृङ् एव भवति इति भावः। एवं खलु। भविष्यति अपि लृङ् एव खलु। भविष्यतः अपि अत्र सम्बद्धः वर्तते खलु कालत्रयसामान्यत्वात्। एवं किल। अतः एवमत्र उदाहरणं द्रष्टव्यं, सूत्रस्य च अर्थस्य सङ्गतिः कर्तव्या। व्याख्यात्रा कारिता एव, तथापि अस्माभिः पुनः पुनः यदि सूत्रार्थस्य सङ्गतिः क्रियते तदा विषयः स्पष्टतां याति। ततः व्याख्याता कथयति अलमिति सम्भावने सिद्धः प्रयोगश्चेत् इति सुवचम्। तथा चेत् विभक्तिविपरिणामादिकं न कर्तव्यं भवेत्। अलमिति सम्भावने सिद्धः प्रयोगश्चेत्, परन्तु भेदः कः?
संभावने अलमिति सिद्धः प्रयोगश्चेत् इति व्याख्यात्र पदानि इतस्ततः एव खलु स्थाप्यमानानि वर्तन्ते। पदेषु एव नाम मूलसूत्रे विद्यमानानि सूत्राणि एव इतस्ततः स्थाप्यमानानि वर्तन्ते। अलमिति संभावने सिद्धः प्रयोगश्चेत् एतानि पदानि तु संभावने लमिति चेत् सिद्धः प्रयोगे अत्रापि इमानि सर्वाणि पदानि सन्ति एव। अतः पदानि इतस्ततः कृत्वा इति सुवचं नाम एवं सूत्रं क्रियते चेत् सम्यक् भवति इति कथनं किञ्चिदत्र दृढाभिप्रायपरकं न भासते। अथवा द्रष्टव्यं कदाचित् शेखरात् अयं विचारः व्याख्यात्रा उद्धृत्य स्थापितः स्यात्। तत्र एवं सूत्रार्थकरणे तत्र विभक्तिविपरिणामादिकं नापेक्षितं स्यात् इति कदाचित् तत्र प्रतिपादितं स्यात्। उद्ग्रन्थः द्रष्टव्यः सकृत्। व्याख्या एव यदि एतावत् कथयन् अस्ति सुवचं तर्हि तु चिन्तनीयं। यतः अलमिति संभावने सिद्धः प्रयोगश्चेत् इति अन्वयमुखेन उक्तम् इव भाति। नाम सूत्रम् अन्वयमुखेन उक्तं वर्तते इति इव भाति। वस्तुतः इमानि सर्वाणि अपि पदानि सूत्रे सन्ति एव खलु। अतः का अत्र सुवचता इति जायते जिज्ञासा। भवतु। प्रत्युदाहरणं मूले अस्ति। सिद्धः प्रयोगे किम्? नाम पर्याप्त्यर्थकस्य अलम् इत्येतस्य प्रयोगः क्रियते चेत् किम् इति चेत् तत्र उच्यते मूले अलङ्कृष्णो हस्तिनं हनिष्यति। अत्र लृडेव भवति, लिङ् न भवति। कृष्णः अलं पर्याप्तः वर्तते। यद् अयं हस्तिनः अधुना हनिष्यति इति भावः। व्याख्याता अग्रिमं सूत्रं प्रति इङ्गितं करोति। विभाषा धातौ तत्र मूले अस्ति विभाषा धातौ संभावनवचने यदि। विभाषा इति प्रथमान्तं पदं भवति, धातौ इति सप्तम्यन्तं भवति, संभावने इत्यपि सप्तम्यन्तं भवति, संभावनवचने इति सप्तम्यन्तं भवति, अयदि इत्यपि सप्तम्यन्तं भवति। न यद् अयद् तस्मिन् अयदने इति अत्र रूपं भवति। व्याख्याता कथयति अयदि छेद अयदिति छेदः न तु यदिति। मूले उच्यते पूर्वसूत्रमनुवर्तते। अर्थात् संभावने लमिति चेत् सिद्धः प्रयोगे। अतः सः प्राक्तनसूत्रे यः विषयः पठितः सः सुष्ठु बुद्धौ स्थापनीयः। तस्य अनुवर्तनमत्र वर्तते। कथयति मूले संभावने धातौ उपपदे उक्ते अर्थे लिङ् वा स्यात्, न तु यच्छब्दे, न तु यदिति। अर्थात् संभावनार्थद्योतकः यः धातुः तादृशधातौ उपपदे नाम धातोः उपपदत्वमत्र स्वीक्रियते। तस्मात् प्रकृते लिङ् विकल्पेन भवति। इति सूत्रस्य अर्थः। ततः मूले कथयति पूर्वेण नित्यं प्राप्ते वचनं। नाम पूर्वेण प्रकृते असिद्धः प्रयोगे नित्यं लिङ् प्राप्तः एतेन विकल्प्यते इति भावः। पक्षे लृट्लकारः भविष्यति।
उदाहरणं सम्भावयामि इति व्याख्याता कथ्यते। मूले पश्यामश्चेत् सम्भावयामि भुञ्जीत भोक्ष्यते वा भवान्। भवान् भुञ्जीत इति लिङ् अस्ति, भुजपालनाभ्यवहारयोः इति धातुः। भोक्ष्यते वा पक्षे, यस्मिन् पक्षे लिङ् न भवति तस्मिन् पक्षे लृट् इति भावः। व्याख्यातः कथयति प्रायेण भोक्तुं समर्थः इत्यर्थः। अत्र सिद्धाप्रयोगे सत्यपि तत्र एतादृशं सम्भावनं गम्यमानं भवति यत्र प्रौढिर्वर्तते, अलमर्थो वर्तते। इति उदाहरणं। मूले प्रत्युदाहरणं नाम दलकृत्यम् उच्यते। अयदि किं सम्भावयामि यद् भुञ्जीथास्त्वम्। अत्र यद् इत्येतस्य प्रयोगः अस्ति इति कृत्वा लिङ्गः अत्र विकल्पः न भवति। एवं खलु। भुञ्जीथाः इति गतसूत्रेण नित्यमेव लिङ् भवति इति भावः। विकल्पः न भवति, अन्यथा पक्षे तत्र भोक्ष्यसे इत्यपि स्यात् इति एतत् सूत्रगतः अयं विशेषो भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं वर्तते हेतुहेतुमतोर्लिङ्। भवन्तः स्मरेयुः तत्र लिङ्निमित्ते लृङ् क्रियादिवत्तौ इति सूत्रपठनवेलायां लिङ्निमित्ते इत्येतस्य अवगमने हेतुहेतुमतोर्लिङ् इत्येतस्य तत्र चर्चा अस्माभिः सूत्रस्य कृता आसीत्। कः नाम हेतुः, किञ्च नाम हेतुमत्वम्, अथवा कश्च नाम हेतुमान्। तत्र उदाहरणमुखेन अस्माभिः दृष्टमासीत्। हेतुः कारणं, हेतुमत् कार्यम्। हेतुश्च हेतुमांश्च हेतुमन्तौ तयोः हेतुहेतुमतोः, अथवा हेतुश्च हेतुमच्च हेतुहेतुमती तयोः हेतुहेतुमतोः एवमपि विग्रहः कर्तुं शक्यते नपुंसकपरतया अपि। नाम हेतुमच्छब्दः नपुंसके पुल्लिङ्गे वा द्रष्टुं शक्यः विग्रहेषु। अस्तु, लिङ् इति तु प्रथमान्तं भवति इत्युक्तमेव। हेतुहेतुमतोः इति सप्तम्यन्तं भवति। हेतुमान् पुनः अथवा हेतुमच्छब्दे पुनः अत्र तद्धितसम्बद्धः विग्रहः भवति। हेतुः अस्य अस्ति इति हेतुमत् अथवा हेतुमान्। स च मतुप् तदस्यास्त्यस्मिन् इति मतुप् इत्यत्र अस्माभिः पठित एव। सम्यक्। ततः अग्रे कथयति व्याख्यातः पूर्वसूत्रात् विभाषानुवृत्तिं मत्वा आह वा स्यादिति मूले शेषपूर्णेन सूत्रार्थः उच्यमानः अस्ति। विभाषाधातौ सम्भावने लमिति चेत् विभाषाधातौ सम्भावने यदि इत्यस्मात् सूत्रात् तत्र विभाषा इति अनुवर्तते। अतः हेतुहेतुमतोः लिङ् वा विकल्पेन भवति इति भावः। पक्षे लृट्। तत्र तदेव व्याख्यातः कथयन्नेव अस्ति। पक्षे लृट् अग्रे
सूत्रार्थं सरलतया कथयन्नस्ति व्याख्याता। हेतुभूते फलभूते वा अर्थे, हेतुः कारणं, हेतुमत् फलम् अथवा कार्यं। हेतुभूते हेतुभूते फलभूते वा अर्थे वर्तमानात् धातोः लिङ् वा स्यात् इति यावत् द्वे उदाहरणे प्रदत्ते वर्तेते। मूले पश्यामः। प्रथमं कृष्णं नमेत् चेत् सुखं स्यात्। नैव कृष्णं सत्यं, कृष्णं नमेत् चेत् सुखं यायात्। सुखस्य प्राप्तिं कुर्यात् इति। तर्हि प्रकृते कृष्णस्य कृते नमस्कारः तत्र हेतुः वर्तते, अर्थात् कारणं वर्तते। कृष्णस्य कृते नमस्कारस्य फलम् अथवा कार्यं सुखप्राप्तिः वर्तते। अतः हेतुहेतुमद्भावः अत्र वर्तते इति कृत्वा उभयत्र लिङ् भवति। हेतुभूते फलभूते वा अर्थे वर्तमानात् धातोः लिङ् भवति। कृष्णं चेत् नमेत्, नमेत् इति लिङ् वर्तते। सुखं यायात्, या धातोः यायात् इति लिङ् वर्तते, विधिलिङ् इति भावः। उदाहरणान्तरं नैव, उदाहरणं तु एकमेव अस्ति, परन्तु पक्षे, यतः विकल्पेन भवति खलु अयं लिङ्, अतः पक्षे कृष्णं नंस्यति चेत् सुखं यास्यति, एवं खलु। कृष्णस्य कृते नमस्कारं करिष्यसि यदि तर्हि सुखं प्राप्स्यति इति भावः। या प्रापणे इति भवति खलु धातुः। तत्र प्रकृते काशिकां पश्यामः यदि, तर्हि तत्र किञ्चित् उदाहरणेषु भेदः दृश्यते। विषयः अयमेव। उत्तरेण चेदयायात् शकटन्न पर्यावर्तेत्, पर्यावर्तेत् अथवा पर्यागच्छति इति किमपि अस्ति तत्र। विषयस्तु एष एव। अस्तु, अत्र वार्तिककारस्य किञ्चन मतं वर्तते। वार्तिकमस्ति अत्र, व्याख्याता कथयति भविष्यत्येवेति। मूले पश्यामः, भविष्यत्येवेष्यते। भविष्यति एव अयं, भविष्यतः अर्थे एव अयं लिङ् इष्यते इति भावः। कुतः कथयति, लिङित्यनुवर्तमाने पुनर्लिङ्ग्रहणात् इति भावः। नाम लिङ् इति तु अनुवर्तते एव खलु, अतः पुनः लिङ्ग्रहणात् अयं लिङ् भविष्यतः अर्थे एव वक्तव्यः इति भावः। एवं खलु। कथयति इति हेतोः, व्याख्याता कथयति हन्तीति, नाम तत्र उदाहरणं दत्तं खलु, नेह हन्तीति पलायते। हन्ति मारयति इति कृत्वा पलायनं करोति, मारणं करोति, अतः पलाये इति कश्चन चिन्तयति। तत्र इदं वाक्यं प्रवर्तते, हन्तीति पलायते। व्याख्याता कथयति इति हि हेतौ, नाम हन्ति इति, हन्तीति पलायते इति वाक्ये इति यद् अव्ययं प्रयुक्तं तद् हेतौ वर्तमानकालिकहननात् हेतोः इत्यर्थः। अत्र लिङ्निमित्तसत्वात् भविष्यति तु क्रियादिपत्तौ च लृङ्, भविष्यति तु क्रियादिपत्तौ भूते च लृङ्। परन्तु भूतार्थः कथमत्र उपतिष्ठते,
यत् भविष्यत्येवेष्यते इत्युक्तं खलु न अयं लिङ् भविष्यति एव वक्तव्यः एवकारोपि अस्ति भविष्यति एव इष्यते भविष्यत्काले एव कः अयं लिङ् इति भावः तथा चेत् भूतार्थचर्चा व्याख्यात्रा कुतः क्रियमाणा वर्तते इति पङ्क्तेः स्वारस्यमितोपि द्रष्टव्यं व्याख्यातुं कथयन्नस्ति खलु अत्र लिङ्निमित्तसत्त्वात् नाम लिङ्निमित्तत्वम् अस्ति तु सत्यं भविष्यति तु तद् न तर्हि भविष्यति इति उच्यमानमस्ति तर्हि व्याख्यातुः मते अत्र कालत्रयत्वमपि गम्यमानम् अस्ति तर्हि वार्तिकस्य का गतिः वार्तिकं भविष्यति एव इष्यते अयं लिङ् भविष्यति एव इष्यते अस्तु तर्हि कालत्रयत्वमपि स्वीक्रियेत यदि तर्हि भविष्यति लिङ् तद्भिन्नकाले तु नाम भूते तर्हि नाम भूतोपि अस्ति तत्र इति पश्यामः भूते तर्हि लिङ् इति न वा तर्हि भूते लृङ् एव स्यात् वर्तमाने तर्हि लिङ् न स्यात् लृटेव स्यात् परन्तु तथापि वक्तुं न शक्यते वर्तमाने तु लडेव उच्यमानः अस्ति खलु तत्र प्रत्युदाहरणे नेह हन्ति इति पलायते एवं खलु अतः एते अंशाः अत्र विचारणीयाः अहं तु चिन्तयामि नाम भविष्यत्येव इष्यते नाम अयं लिङ् भविष्यति एव भवति इति स्पष्टं वर्तमाने न भवति अतः हन्ति इति पलायते इत्येव उच्यते भूते चेत् तर्हि तत्र लृङ् वक्तव्यः कुतः भूते च इति अधिकाराश्रयणात् व्याख्यात्र लिङ्निमित्तत्वात् भविष्यति इति यदुच्यमानं वर्तते परन्तु क्रियातिपत्त्यर्थः अतिरिक्तः तत्र उच्यमानः वर्तते प्रकृते क्रियातिपत्तिरेव खलु कृष्णं नंस्यति चेत् सुखं यास्यते क्रिया एतावता न जाता वर्तते अतिपत्तिरेव अनिष्पत्तिरेव परन्तु भविष्यति एव अर्थे इति उच्यमानमस्ति चेत् तत्र लिङ् इति उच्यते तर्हि पक्षे लृङ् इत्यपि वा स्यात् इत्येव चिन्तयामः व्याख्यातुः पङ्क्त्या यदि पश्यामः तर्हि मूले तु विषयः स्पष्टः अस्ति एव नाम सरलतया अवगन्तुं शक्यते इति भावः अस्तु एतावान् विशेषः अस्मिन् सूत्रे भवति हेतुहेतुमतोर्लिङ् इत्यत्र इदानीं वयम् अग्रिमं सूत्रं पश्यामः अग्रे सूत्रं वर्तते इच्छार्थेषु लिङ् लोटौ इति तत्र इच्छार्थेषु इति सप्तम्यन्तं भवति सप्तमी विभक्तेः एकवचनान्तं भवति लिङ् लोटौ इति प्रथमाविभक्तेः द्विवचनान्तं वर्तते तत्र इच्छा अर्थः येषान्ते इच्छार्थाः धातवः विशेष्यत्वेन अत्र पदं ग्राह्यं तेषु इच्छार्थेषु बहुव्रीहिः भवति धातोः प्रत्ययः परश्च इत्यादिकं सर्वत्र अनुवर्तते लिङ् च लोट् च लिङ् लोटु इतरेतरयोगद्वन्द्वः भवति स्पष्टः एव अस्ति विषयः धातोः प्रत्ययः परश्च इत्यादिकम् अनुवर्तते व्याख्याता कथयति मूले साक्षात् उदाहरणमेव उक्तं परन्तु व्याख्याता सूत्रार्थं कथयन्नस्ति इच्छार्थकधातुषु प्रयुज्यमानेषु लिङ् लोटौ स्तः लिङ् अपि भवति लोड् अपि भवति इति भावः इच्छार्थकधातुषु प्रयुज्यमानेषु कथयति सर्वलकारापवादः
अन्ये लकाराः यथा यथमत्र प्राप्ताः भवन्ति चेदपि तेन भवन्ति एतौ द्वौ एव भवतः इति। यदि धातुः इच्छार्थकः अस्ति एवं खलु। ततः अग्रे कथयति व्याख्याता असमानकर्तृकविषयम् इदम् एवं खलु। उदाहरणेषु ज्ञास्यते, नाम तत्र क्रियाद्वयं भवति, परन्तु क्रियाद्वयस्यापि असमानकर्तृत्वं भवति, धातुद्वयस्यापि असमानकर्तृत्वं भवति, धातुद्वयोपात्तक्रियायाः असमानकर्तृत्वं भवति इति भावः। एवं खलु। अग्रे कथयति समानकर्तृकेषु तु लिङ् च इति वक्ष्यते। अग्रे वक्ष्यते कुतः समानकर्तृत्वम् असमानकर्तृत्वम् इति विषयः अत्र आयातः इति चेत्, समानकर्तृकेषु तुमुन् इति एकं सूत्रमग्रे अस्ति अष्टाध्याय्यां, तद् कृदधिकारे वक्ष्यते इति व्याख्यात्रा सूचयिष्यते। अस्तु, उदाहरणं प्रविशामः। इच्छामि इति मूले पश्यन्तु। इच्छामि भुञ्जीत भुङ्क्त्वा भुङ्क्तां वा भवान्। कथं भुञ्जीत भवान् इति इच्छामि इत्यन्वयः, अथवा भुङ्क्तां भवान् इति इच्छामि इत्यन्वयः। तर्हि इषु धातुः इच्छार्थकः अस्ति एव खलु। एवमेव अन्येपि इच्छार्थकाः धातवः भवन्ति यदि, तेपि द्रष्टव्याः अत्र। अत्र वार्तिकं व्याख्याता कथयति कामप्रवेदने इति। मूले पश्यामश्चेत् कामप्रवेदने इति वक्तव्यम्। स्वाभिप्रायाविष्करणं कामप्रवेदनम् इति उक्तं खलु पूर्वम्। व्याख्याता कथयति परं प्रति स्वाभिप्रायाविष्करणे इच्छार्थेषु लिङ्लिटौ इति विधिरित्यर्थः। परं प्रति स्वाभिप्रायाविष्करणे अर्थे कामप्रवेदने अर्थे इति वा अनयोः लिङ्लोटोः विधानं वक्तव्यमिति भावः। तच्च इच्छामि भुञ्जीत इच्छामि भुङ्क्ताम् इत्यत्र अस्ति एव। इच्छामि भुञ्जीत भवान् इच्छामि भुङ्क्तां भवान् इत्यत्र अस्ति एव कामप्रवेदनार्थः। तर्हि क्व नास्ति इति चेत् कथयति नेह, मूले नेह इच्छन् करोति इति व्याख्याता कथयति। इच्छन् करोति इति मूले अस्ति, नेह इच्छन् करोति। अत्र तु परं प्रति स्वाभिप्रायाविष्करणं नास्ति एवं खलु। तदेव व्याख्याता कथयति परं प्रति स्वाभिप्रायाविष्करणाभावान् लिङ्लोटौ इति भावः। परं प्रति स्वाभिप्रायाविष्करणं नास्ति इति कृत्वा लिङ्लोटावपि अत्र न भवत इति भावः। एवं खलु। अग्रे कथयति कामप्रवेदने कच्चिदिति सूत्रं तु प्रकरणादिना यत्र कामप्रवेदनं न त्विच्छार्थकम् उपपदम् अस्ति तद्विषयम् इति बोध्यम्। अतः कामप्रवेदने कच्चित् तेनैव तत्र लिङ्गः प्रवर्तनं भवति। अतः लिङ्ग्रहणमत्र किमर्थम् इति न शङ्कनीयं, तस्य कारणमत्र उच्यमानं वर्तते। प्रकरणादिना यत्र कामप्रवेदनं गम्यते तत्रैव, न तु इच्छार्थकम् उपपदम् अस्ति तद्विषयम्। अत्र तु अस्य कृते तु इच्छार्थकम् उपपदम् अपेक्षितं भवति, इच्छार्थकः धातुः अपेक्षितः भवति। एवं खलु। इति व्यत्यासः सूत्रद्वयेपि वर्तते इति भावः। यदा प्रकृतसूत्रे कामप्रवेदनम् इति वक्तव्यमिति वार्तिकं वयं पुरस्कृत्य चर्चां कुर्मः तदा। समीचीनम्। इति एतत् सूत्रगतः विशेषः भवति। अग्रे कथयति व्याख्याता इतः उत्तरसूत्रं समानकर्तृकेषु तुमुन् इति तु कृदधिकारे व्याख्यास्यते। कृदधिकारे
इदं सूत्रं व्याख्यास्यते इति भावः। सम्यक् अग्रे कथयति। तर्हि इदानीं ततः अपि अग्रिमं सूत्रं नाम इच्छार्थेषु लिङ्लोटौ तदनन्तरं समानकर्तृकेषु तुमुन् तदग्रे पठिष्यते। यथा तुमुन् कृतप्रत्ययः। सम्यक्। यद्यपि येषां लकाराणामपि कृतसंज्ञा अस्ति खलु, धातोः अधिकारे कृतविहिताः तिङ्भिन्नाः प्रत्ययाः कृतसंज्ञकाः भवन्ति। लकाराणामपि लट् लुट् इत्येतेषामपि कृतसंज्ञा अस्ति, परन्तु विशेषेण प्रकृते येषु कृतसंज्ञकेषु लकाराः पृथक् कृत्य अत्र व्याख्यायमानाः वर्तन्ते अथवा तेषाम् अर्थाः उच्यमानाः वर्तन्ते। अतः लकारभिन्नाः कृतः ये सन्ति ते तु अग्रे व्याख्यास्यन्ते। तत्रैव तुमुनः अपि व्याख्या भविष्यति इति भावः। अस्तु, अग्रिमं सूत्रं भवति लिङ् च इति। सूत्रे लिङ् इति प्रथमं पदं भवति, प्रथमान्तं। च इति तु अव्ययं भवति। एवं खलु। प्रकृतसूत्रं प्रति समानकर्तृकेषु तुमुन् इत्यतः तुमुन् इच्छार्थेभ्यः लिङ्लोटो इत्यतः इच्छार्थेभ्यः इति च अनुवर्तते। धातोः प्रत्ययः परश्च इति च अत्र सम्बध्यते। तुमुनः तु अत्र चर्चा नास्ति। अस्तु, पश्यामः। व्याख्याता कथयति समानकर्तृकेषु, समानः कर्ता येषां ते समानकर्तृकाः, इच्छार्थेषु इति च अनुवर्तते। तुमुन् इति नानुवर्तते इति कथयन्नस्ति। तस्य विषये न कथयन्नस्ति। अस्तु, तदाह समानेत्यादि मूले पश्यन्तु। समानकर्तृकेषु इच्छार्थेषु लिङ् भवति इति सूत्रस्य अर्थः। वृत्तौ अपि नाम काशिकावृत्तावपि इच्छार्थेषु समानकर्तृकेषु धातुषु बहुपदेषु धातोः लिङ् प्रत्ययः भवति इत्येव उच्यते। सम्यक्। ततः अग्रे सूत्रार्थः ज्ञातः। इदम् उदाहरणं भुञ्जीय इति इच्छति। तदेव कथ्यते। अत्र भोक्तुरेव ईशिकर्तृत्वात् समानकर्तृकत्वं। भुञ्जीय इत्यनेन भोजनक्रिया या ज्ञाप्यते अथवा या ज्ञायते, इच्छति इत्यनेन च एषणक्रिया या ज्ञायते, अनयोः द्वयोः अपि क्रिययोः एकः एव कर्ता कश्चन अस्ति। कश्चन भुञ्जीय इति इच्छति, अहं खादामि इति इच्छति इति भावः। व्याख्याता कथयति समानकर्तृकेषु इच्छार्थेषु लोटः निवृत्त्यर्थम् इदं सूत्रम्। लोटः प्रवृत्तिः अत्र न स्यात् इत्येतदर्थं प्रकृते इदं सूत्रम् आरब्धं वर्तते। लिङः विधानमेव। एवं खलु। तत्र पूर्वमुक्तमासीत् खलु असमानकर्तृकविषयम् इदं पूर्वम् इच्छार्थेषु लिङ्लोटु इत्यत्र समानकर्तृकेषु तु लिङ् च वक्ष्यते। अतः इच्छार्थेषु लिङ्लोटु इत्यनेन प्रकृते लोट् न भवति। एवं खलु। तस्य निवृत्त्यर्थं वस्तुतः इदं लिङ् च इति सूत्रम् आरब्धं वर्तते। एतदारम्भद्वारा एव तत्र समानकर्तृकत्वम् इति न सम्बध्यते। क्व इच्छार्थेषु लिङ्लोटु इत्यत्र इति भावः। व्याख्याता कथयति क्रियादिपत्तौ तु भविष्यति नित्यं लृङ्, नाम क्रियादिपत्यर्थः अस्ति तर्हि तु भविष्यति नित्यं लृङ् भूते च इति अधिकारः सम्पूर्णः। सः अधिकारः अत्रापि अन्तर्भवति इति भावः।
एवं खलु इति एतत् सूत्रगतः कश्चन विशेषः अग्रिमं सूत्रमादाय वयम् अग्रिमे पाठे उपस्थिताः भविष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च लकारार्थप्रकरणस्य अस्माकं क्रमे सप्तमः एष पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।